सहस्रशीर्षा पुरुषः सर्वत्वा आद्यतिष्ठद्दशाङ्गुरम् पुरुष एवेदहि सर्वं यद्भूतं यच्च भव्यं युधानुतपस्येषाः यदन्नेनातिरोहति एतावानस्य महिमा अधोच्छायागश्च पुरुषः आगोस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवैत्पुरुषः पादस्येहाभवात् पुनः ततोऽश्वव्यक्रामत् शासनासने अभि तस्माद् विराडजायत विराजो अधिपुरुषः स जातो अद्यरिच्यत पश्चात् ग्रीष्मैर्मत्सरद्भिः सभास्यासन्तरिवयः त्रिसप्तसविधपुटाः देवायज्ञं तन्वानाः अवघ्नं पुरुषं कविम् सम्यक् बर्हिषि प्रौढ्यन्वा पुरुषं जातमकृतः तेन देवाय जन्तान् आरण्यान् ग्राम्याश्च ये यत्पुरुषं यदधुः तदिदा व्यकल्पयन् मतं किमस्य कौ बाहू तावूरो बाधा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैस्यः पद्यागं शूद्र अजायत चन्द्रमानसो जातः चक्षुः सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोऽभ्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रा देवानां पुरोहितः पूर्वो